इदं वाक्यलक्षणे आस्म खलु। वाक्यस्वरूपमाह वाक्यं स्याद् योग्यताकाङ्क्षा सत्ययुक्तः पदोच्चयः। योग्यता पदार्थानां परस्पर संबंधे बाधाभावः। पदार्थाः पदैः अभिधीयमानाः। पदार्थाः पदस्य अर्थाः। वाक्ये बहवः शब्दाः प्रयुज्यन्ते। शब्दैः अर्थाः प्रतिपाद्यन्ते। प्रतिपादितानाम् अर्थानां मध्ये परस्पर सम्बन्धः सम्यक् भवेत्। सम्बन्धे यदि बाधा अस्ति तर्हि तादृशबाधयुक्त अर्थप्रतिपादकं वाक्यं न भवति। पदोच्चयस्य एतदभावेऽपि वाक्यत्वे वह्निना सिञ्चति इत्याद्यपि वाक्यं स्यात् एवम् आक्षेपः। पदोच्चयः नाम पदसमूहः। पदसमूहे योग्यता नास्ति चेदपि वाक्यत्वं स्वीक्रियते चेत् एतद् वाक्यम् इति वयं स्वीकुर्मः इति उच्यते चेत् वह्निना सिञ्चति इत्येतदपि वाक्यं स्यात्। वाक्यं भवतु तर्हि भवान् व्यवहारं दर्शयतु। व्यवहारं दर्शयतु। न भवति अग्निः पठति दर्शयतु। अग्निः पठति न भवति। जलं शृणोति। श्रवणक्रियायां जलस्य अन्वययोग्यता नास्ति। व्यवहार एव न भवति जगति ईदृशे वाक्ये। किमर्थम्? अर्थानां परस्परसम्बन्धे बाधा अस्ति। अतः योग्यता नास्ति इति भवति। योग्यतायाः अभावे पदोच्चयः वाक्यं न भवति। पदसमूहः न वाक्यं। तर्हि योग्यता आवश्यकी इति जातम्। अग्रिमं किमस्ति? अग्रिमम् आकाङ्क्षा। योग्यता आकाङ्क्षा आसक्ति। आकाङ्क्षा प्रतीतिपर्यवसान विरह। एतदपि ह्यः किञ्चित् अस्माभिः दृष्टमेव। प्रतीतिर्नाम बोधः ज्ञानं। पर्यवसानं नाम समाप्तिः। विरहः नाम अभावः। प्रतीतिसमाप्तेः अभावः स च श्रोतुः जिज्ञासारूपः। तस्य सम्यक् ज्ञापनाय अन्यदेकमुक्तवान् दर्पणकारः। प्रतीतिपर्यवसानविरहः नाम श्रोतुः जिज्ञासारूपः सः भवति। ततः परं किं इति श्रोतुः जिज्ञासा भवति। जिज्ञासायुक्तविन्यासः भवेत्। श्रोतुर्जिज्ञासारूपः भवति विरहः। श्रोतुर्जिज्ञासारूपा आकाङ्क्षा। आकाङ्क्षापि भवेत्। आकाङ्क्षा न भवति चेत् किं भवति? किमर्थं वृथा आकाङ्क्षा स्वीक्रियते इति चेत् दर्शयति। निराकाङ्क्षस्यापि पदोच्चयस्य यदि वाक्यत्वं स्वीक्रियते, आकाङ्क्षारहितस्यापि पदसमूहस्य यदि वाक्यत्वं स्वीक्रियते तर्हि किं भवति? गौः, अश्वः, पुरुषः, हस्ती परस्परम् आकाङ्क्षा नास्ति। उक्तवान् तथा एव। गौः, अश्वः, हस्ती, आसनं, मृत्तिका, पक्षी। अग्रे किम् इति न भवति। रामः सीतालक्ष्मणाभ्यां वनं गच्छति इत्यत्र अस्ति। सामग्रेण आकाङ्क्षा उत्पद्यते। पुनः सर्वेषाम् एवं सैकल् वत् चक्रवत् तत्र अन्वयः अपि सम्भवति। निराकाङ्क्षस्य वाक्यत्वे एवं गौः, अश्वः, पुरुषः, हस्ती
एवं पदसमूहः ईदृशपदसमूहः अपि वाक्यं स्यात्। तर्हि आकांक्षा अपि आवश्यकी इत्यर्थः। आकांक्षा आवश्यकी। पुनः पदपदार्थानां यः सम्बन्धः अस्ति सः अपि सम्यक् भवेत्। योग्यता, अर्थसम्बन्धी अंशः योग्यता। पुनः आसक्तिः इत्यस्ति। आसक्तिः बुद्ध्यविच्छेदः, बुद्धेः अविच्छेदः आसक्तिः। आसक्तिः इति शब्दस्य मूलार्थः भवति सामीप्यम्। आसक्तिः आसन्नः प्रत्यासन्नः नाम समीपस्थः। प्रत्यासन्ने नभसि दयिता जीवितालम्बनार्थी जीमूतेन स्वकुशलमयीं हारयिष्यन् प्रवृत्तिं स प्रत्यक्रैः कुटज कुसुमैः कल्पितार्घाय तस्मै प्रीतः प्रीतिप्रमुखवचनं स्वागतं व्याजहार। मेघदूते प्रत्यासन्ने नभसि। श्रावणमासः यदा समीपमागतः तदा प्रत्यासन्ने नभसि। आसन्नं समीपस्थम्, आसक्तिः सामीप्यम्। आसक्तिरावश्यक। आसक्ति इति शब्दस्य तम् आसक्तिर्नाम कथम् इति प्रश्नः भवति। किञ्चित् स्थलमस्ति चेत् सामीप्यादिकम् अस्माभिः गणयितुं शक्यं भवति। तत् भाषायाः किं सामीप्यं? सामीप्यं नाम किम्? इत्थं सामीप्यं वा? किं सामीप्यं? बुद्धि अविच्छेदः। बुद्धेः विच्छेदस्य अभावः, बुद्धिविच्छेदः न भवेत्। आसक्तिः इति भवति। बुद्धिविच्छेदः भाषणे सम्भवति वा? सम्भवति। भाषणे बुद्धिविच्छेदः सम्भवति। तथा वक्तारः केचन लभ्यन्ते। उदाहरणं वदतु। उदाहरणं मनमोहन सिंह भाषणं करोति। अद्य एवं पश्यतु, वयं सर्वे करोति। वृद्धः अत्र अरे प्राक् कं शब्दम् उक्तवान् इति इदानीं वयं विस्मरामः। महता उत्साहेन किं वदति इतस्ततः पश्यति। टेबल फैन भवति। बुद्धिविच्छेदः भवति। एवं भाषणं करोति। पुनः प्रतिभा पाटिल तथैव भाषणं। प्रतिभा पाटिल भाषते बुद्धेः विच्छेदः भवति। बुद्धिविच्छेदः भवतु नाम बुद्धिविच्छेदः भवति चेत् वाक्यार्थग्रहणं न शक्यं। वाक्यार्थग्रहणं न भवति चेत् न व्यवहारः। भारतस्य राष्ट्रपति प्रतिभा पाटिल इति लज्जास्थानं। प्रतिभा पाटिल भारतस्य राष्ट्रपतिः। आसक्तिः बुद्धेः अविच्छेदः। बुद्धिः यदा शब्दान् गृह्णाति तदा ग्रहणकाले तत्र शब्दग्रहणविच्छेदः न भवेत्, अनुस्यूततया भवेत्। तर्हि विलम्बेन उच्यते चेत् विच्छेदः भवति। तर्हि शीघ्रम् उच्यताम् इति चेत् अधिकं शैघ्र्यमपि विच्छेदं जनयति खलु। अधिकं शैघ्र्यम् अस्ति चेदपि विच्छेदः भवति। भवान् गत्वा किमपि करोति, महान् कालः अस्ति अस्माकं कृते एव। कालं स्वीकृत्य तदा
कालं स्वीकृत्य उच्चारयति। एवं न सन्ति वा केचन? भवतां इति पृच्छति। भवतः नाम किम् इति पृच्छति। भवतः किम्? कुत्रचित् धावति वा? स्थानं त्यक्त्वा धावति वा? सन्तु सन्तु करोतु। बुद्धिविच्छेदः भवति। तेन वाक्यग्रहणं न भवति। यदा वाक्यार्थग्रहणं न भवति तेन व्यवहारः अपि न शक्यते। वाक्यस्य यत् कार्यं तत् कार्यम् असिद्धं भवति। एवं मान्द्यम् अपि अधिकं भवति चेत् वाक्यार्थग्रहणं न शक्यं। वाक्यस्य शैघ्र्यं भवति चेदपि न शक्यम्। उचितः कश्चन मध्यस्तरः अस्माभिः आश्रयणीयः। तत्रापि किञ्चित् वेरियेशन् भवति चेदपि वाक्यार्थग्रहणं शक्यते। शैघ्र्यं भवति चेत् यः यः वर्णः यस्मात् यस्मात् स्थानात् निष्पादनीयः अस्ति तस्मात् स्थानात् तस्य वर्णस्य निष्पादनं यथायोग्यम् अशक्यं भवति, न भवति। विच्छेदः न भवेत्। अस्माकं परिचितः कश्चन सः वाक्यमेव पृथक् करोति। सः आङ्ग्लभाषया वक्तुम् इच्छति। I come, no. I am coming to home. Sorry, from home. इति करोति। अरे बुद्धिविच्छेदः भवति। एवं बहुत्र शब्दाः इतस्ततः क्रियन्ते चेत् बुद्धिविच्छेदः भवति। सारी इति कथयति। टू होम इति यद् असत्युक्तं तत् न सारी फ्रॉम होम इति भवति। तत् पूर्वं किम् उक्तवान् विस्मर्यते। तत् बुद्धिविच्छेदः भवति। आसक्तिः न भवति। आसक्तिः बुद्धि बुद्ध्यविच्छेदः इति शब्दः अस्ति। यदि बुद्धिविच्छेदे सत्यपि पदोच्चयस्य वाक्यत्वम् अङ्गीक्रियते तर्हि एवं भवति। बुद्धिविच्छेदेऽपि वाक्यत्वे इदानीम् उच्चरितस्य देवदत्तशब्दस्य दिनान्तरोच्चरितेन गच्छति इति पदेन संगतिः स्यात्। दिनान्तरं नावश्यकं। निमेषान्तरे उच्चारः भवति चेदपि चतुर्भ्यः शब्देभ्यः परम् अन्वयग्रहणं न भवति। इदानीं देवदत्तः इति उच्चारितः उक्त्वा गतवान्। किमर्थमिति न ज्ञायते। अस्मान् दृष्ट्वा देवदत्तः गतवान्। श्वः कुत्रचित् हास्टेल् पार्श्वे लब्धः। ग्रामं किमर्थमिति न ज्ञातम्। परं कदाचित् मार्गे लब्धः गच्छति। एतावन्तं समयं भवान् मा स्वीकरोतु। दिनान्तरोच्चारितेन शब्देन अन्वयः सम्भवतु न, किन्तु ग्रहणं न भवति। वाक्यस्य शीघ्रोच्चारेण अपि वाक्ये अन्वययोग्यता भवितुमर्हति। व्याकरणदृष्ट्या अपि शुद्धं वाक्यमपि स्यात्, किन्तु श्रोत्रा तत् ग्रहीतुं न शक्यम्। न शक्यम्।
तस्मात् बुद्धिविच्छेदः अभवत् चेदपि न भवति। तस्मात् प्रायः सर्वेषु शास्त्रेषु एते त्रयः अंशाः भवन्ति। आकांक्षा, आसक्तिः, योग्यता। योग्यता, आकांक्षा, आसक्तिः न्यायशास्त्रेऽप्यस्ति। अत्यन्तं कम्युनिस्ट् इति स्वीकुर्मः चेत् न्यायशास्त्रं तत्रापि स्वीकारः अस्ति। आसक्तिः। नैयायिकः कम्युनिस्ट् जनाः तो स्वयं किमुच्यते इति कदाचित् न ज्ञायते। पुनः यदुच्यते तत् वेदविरुद्धम् उच्यते। कम्युनिस्ट् जनाः अपि तथैव भारतीयसंस्कृतेः विरुद्धमेव सम्यक् इति कथयति। भारतीयसंस्कृतेः विरुद्धं यद्भवति तत् साधु, तत् श्रेष्ठम्। किन्तु नैयायिकाः अपि अङ्गीकृतवन्तः। आश्चर्यम्। आकांक्षा, आसक्ति, योग्यता एते त्रयः अंशाः भवन्ति चेदेव पदोच्चयः वाक्यं भवितुम् अर्हति, अन्यथा न भवति। तर्हि बुद्धिविच्छेदे अपि वाक्यत्वे इदानीमुच्चरितस्य देवदत्तशब्दस्य दिनान्तरोच्चरितेन गच्छतीति पदेन संगतिः स्यात्। याज्ञवल्क्यशिक्षाग्रन्थे श्लोकः अस्ति, अहं सम्यक् न स्मरामि इदानीम्। अभ्यासार्थे द्रुतावृत्तिः, अभ्यासकाले द्रुतोच्चारः कर्तव्यः, शीघ्रमुच्चारः कर्तव्यः। प्राक्टिस् काले वेदस्य अभ्यासकाले यदा अध्यापनं भवति तदा मन्दावृत्तिः भवेत्। विलम्बा इति शब्दः तत्र प्रयुक्तः, विलम्बावृत्तिः भवेत्। पाठकाले शीघ्रता न भवेत्। पाठकाले शीघ्रोच्चारणं भवति चेत् किमपि न अवगम्यते। पुनः प्रतिपादनकाले मध्यमावृत्तिः भवेत्। एवं किमपि अस्ति, द्रुत, मध्यम, विलम्बा इति वृत्तित्रयम्। वृत्तिर्नाम उच्चारणव्यापारः। वृत्तिः शिक्षाशास्त्रे तथा वृत्तिशब्दस्य सर्वस्मिन् शास्त्रे वृत्तिशब्दः भिन्नं भिन्नम् अर्थं प्रतिपादयति। तस्य संकेतशब्दरूपेण प्रयोगः भवति, सांकेतिकशब्दरूपेण प्रयोगः। व्याकरणशास्त्रे वृत्तिः इति शब्दस्य भिन्नः अर्थः अस्ति। अलङ्कारशास्त्रे वृत्तिशब्दस्य भिन्नः अर्थः। वृत्तिः एवम् अत्र शिक्षाशास्त्रे वृत्तिशब्दस्य भिन्नः अर्थः। एवं सांकेतिकशब्दाः बहवः सन्ति। भावः, व्याकरणशास्त्रे कश्चन अर्थः भावशब्दस्य। वेदान्तादिषु भावशब्दस्य भिन्नः अर्थः, भावपदार्थाः। व्याकरणे प्राय क्रिया इत्यपि अर्थे भावः इति प्रयुज्यते। भावः क्रिया, भावप्रधानमाख्यातम्, क्रियाप्रधानम् इत्यस्मिन् अर्थे। ज्योतिषे भावः इत्यस्ति, विशिष्टार्थे भावः प्रयुज्यते। यत्र सूर्यस्य संक्रमणरेखा भवति, रेखाबिन्दुः, रेखाबिन्दुतः इतः 9 अंशाः, इतः 9 अंशाः, अर्थात् इतः 14.5 डिग्री, इतः 14.5 डिग्री, डिग्री द्वारा गणयामश्चेत् तद् बिन्दुतः इतः इतः पूर्वं पश्चात् अयं भागः भावः भवति। तो भावफलानि इति भिन्नान्येव सन्ति। तस्मात् अलङ्कारशास्त्रे भावः भिन्नः,
सामान्यतः लोके भावः इति शब्दः प्रयुज्यते, एवं भावार्थः, एवम् अस्य वाक्यस्य भावः भवति। साङ्केतिकशब्दाः तथा भवति, वृत्तिशब्दः अपि तथा प्रयुज्यते। द्रुतावृत्तिः अस्माभिः आश्रयितुं शक्या अस्ति कदा? अभ्यासकाले। आवृत्तिः क्रियते खलु, अधीतस्य पूर्वमधीतस्य वेदभागस्य आवृत्तिः क्रियते अस्माभिः। आवृत्तिकाले द्रुतावृत्तिः भवेत्। तो केवलं स्मरणार्थम् अस्माभिः तथा क्रियते। अभ्यासकाले अभ्यासकालेपि मन्दावृत्तिः आश्रयते चेत् अभ्यासः एव न भवति। अध्यापने यथा मन्दं मन्दम् उच्यते तथा मन्दं मन्दम् उच्यते चेत् अभ्यासः न समाप्यते। तस्मात् द्रुतावृत्तिः इति काचित् वृत्तिः स्वीकृता अस्ति, किन्तु वृत्तिः अभ्यासकाले इत्युक्ते। तस्मात् तत्रापि आक्षेपः न शक्यः। शीघ्र्यादपि बुद्धिविच्छेदः भवति। हनुमतः वाग्मित्ववर्णनमस्ति खलु रामायणे, तत्र तथैव उच्यते। वर्तते मध्यमे स्वरे अद्रुतामविलम्बितां वाचम् उच्चारयति कल्याणीम् एवं किमपि आगच्छति। फास्ट् अपि नासीत्, मन्दमपि नासीत्। हनुमतः वाग्मित्वम्। अत्र आकांक्षायोग्यतयोः आत्मार्थधर्मत्वे अपि पदोच्चयधर्मत्वम् उपचारात्। सम्यक् उक्तवान्, अन्यथा आक्षेपः भवति। तो हि काव्यलक्षणे निरूप्यमाणे एषः गुणः शब्दार्थयोः धर्मः न भवति, अयं रसधर्मः इति उक्तवान्। शब्दार्थयोर्मध्ये न भवति, रसे भवति। रसे भवति चेत् सरसौ शब्दार्थमिति वक्तुं युक्तम्। सगुणौ इति न भवति। न हि प्राणिमन्तो देशाः इति वक्तव्ये शौर्यादिमन्तो देशाः इति उच्यते। तथैव भवति अत्रापि। आकांक्षा नाम श्रोतुः जिज्ञासारूपा इत्युक्तवान् खलु। श्रोतुः जिज्ञासा शब्दे भवति वा मनसि भवति? श्रोतुः चित्ते भवति। पुनः बुद्ध्यविच्छेदः इत्युक्तवान्। बुद्ध्यविच्छेदः अपि बुद्धिधर्मः। बुद्धौ एव अस्ति तत्। ग्रहणाग्रहणं बुद्धौ अस्ति खलु। शब्दे ग्रहणाग्रहणमस्ति वा? नास्ति। शब्दः ग्राह्यः भवति। यत्र ग्रहणाग्रहणं भवति तत्र विच्छेदः सम्भवति। तस्मात् न किमुक्तवान् एषः? आकांक्षायोग्यतयोः। सत्यं वदति। एवं न। आकांक्षायोग्यतयोः। आकांक्षा अस्माकम् अन्तःकरणधर्मः। आत्मशब्दः अन्तःकरणार्थे अपि प्रयुज्यते। आत्मा अन्तःकरणम् इत्यस्मिन् अर्थे। सङ्गं त्यक्त्वात्मशुद्धये नाम आत्मनः स्वच्छीकरणं न, अन्तःकरणस्य स्वच्छीकरणम्। योग्यता अर्थधर्मः। सत्यम्। अर्थानां सम्बन्धः खलु। अर्थानां सम्बन्धे बाधराहित्यं योग्यता। तर्हि अर्थधर्मः अयं। पदधर्मः न, पदार्थधर्मः योग्यता न। किन्तु सामान्यतः लक्षणे किमुक्तवान्? योग्यता, आकांक्षा, आसक्तिः एतत् अंशत्रयोपेतः पदोच्चयः। पदधर्मत्वेन उक्तवान् खलु लक्षणवाक्ये। किन्तु योग्यता अर्थधर्मः, जिज्ञासा मनोधर्मः, अन्तःकरणधर्मः, आत्मधर्मः, आत्मनिष्ठः भवति।
पदोच्चयनिष्ठः न भवति। तदेव सः उक्तवान्, आकाङ्क्षा आत्मधर्मः, योग्यता अर्थधर्मः। आकाङ्क्षायोग्यतयोः आत्मार्थधर्मत्वे अपि आत्मधर्मः अर्थधर्मः इति अस्ति चेदपि पदोच्चयधर्मत्वम् उपचारः। उपचारः नाम अप्रधानतया गौणव्यवहारः। गौणव्यवहारः लोके तथा अस्ति। भवान् कुत्र अस्ति? अहं वङ्गदेशे अस्मि इति वदामः। वङ्गदेशे न, वङ्गदेशेपि कुत्र कुत्रापि पर्टिक्युलर् प्रदेशः अस्ति, सामान्यतः तथा व्यवहारः। विश्वविद्यालये अस्मि न, सम्यक् प्रयोगः आसन्दे अस्मि इति वक्तव्यम्। उपचारात् तथा उच्यते। अधिकरणं किञ्चित् भिन्नमपि उच्यते। इत्थं लोके व्यवहारः अस्ति खलु, तथा व्यवहारदृष्ट्या मया तथा शब्दप्रयोगः कृतः अस्ति लक्षणवाक्ये। पदोच्चयधर्मः, आकाङ्क्षा, योग्यता, आसक्तिः, एते त्रयः अंशाः पदसमूहस्य धर्माः इति उपचारात् गौणदृष्ट्या मया उच्यते। आकाङ्क्षा आत्मधर्मः, आत्मधर्मः नाम अंतःकरणधर्मः। योग्यता अर्थधर्मः। तो हि पद अर्थानां सम्बन्धः, तत्र बाधराहित्यं योग्यता। अग्रे वदति वाक्योच्चयो महावाक्यम्। ईदृशः पदोच्चयः योग्यतादि अंशत्रयोपेतः पदोच्चयः वाक्यम्। यदि वाक्योच्चयः भवति, वाक्यसमूहः भवति, तर्हि तत् महावाक्यम्। वाक्योच्चयो महावाक्यम्। महावाक्यं वाक्योच्चयो महावाक्यम् इति वृथा भवान् उक्तवान् वा? न, संप्रदाये अस्ति। वाक्योच्चयः नाम पुनः योग्यताकाङ्क्षासक्तियुक्तः इत्येव मन्तव्यम् इत्यर्थः तो अस्ति एव। योग्यताकाङ्क्षासक्तियुक्तः वाक्योच्चय एव महावाक्यम्। तो हि तथा न भवति चेत् रामः ग्रामं गच्छति इति प्रयोगः। रामः अद्य वनं गच्छति, कृष्णः अद्य युद्धं चालयति। अरे कथं सम्बन्धः? वाक्योच्चयनं वाक्यसमूहः। असम्बद्धानि वाक्यानि समूहे वर्तन्ते चेत् तत् महावाक्यं न इत्यर्थः। परस्परं सम्बद्धानि वाक्यानि एव स्युः, तादृशवाक्यसमूहस्य महावाक्यम् इति व्यपदेशः। योग्यताकाङ्क्षासक्तियुक्तः इत्येव। इत्थं वाक्यं द्विधा मतम्। एवं प्रकारेण वाक्यं द्विधा भवति। वाक्यं महावाक्यम् इति द्वैविध्यम्। इत्थं नाम इत्थमिति वाक्यमहावाक्यत्वेन, वाक्यत्वेन महावाक्यत्वेन च द्वैविध्यम्। बहु सरलं, किमपि नास्ति। अथापि केचन शङ्कां कुर्वाणाः आसन्। दर्पणकारः मञ्चे स्थित्वा पश्यन् अस्ति। केषांचित् चित्ते संशयात् सह मुखे प्रकट्यमानः दृश्यते। महावाक्यमिति कुत्रापि न श्रुतमस्माभिः। लोके वाक्यं वाक्यम् इत्युक्ते महावाक्यं कुत्र अस्ति? प्रमाणमस्ति वा किमपि? उक्तञ्च कैः उक्तं? वाक्यशास्त्रम् इति यत् प्रसिद्धं मीमांसाशास्त्रं तत्र उक्तं। व्याकरणशास्त्रं पदशास्त्रं, न्यायशास्त्रं प्रमाणशास्त्रं,
मीमांसाशास्त्रं वाक्यशास्त्रं। वेदस्य वाक्यं कीदृशमर्थं प्रतिपादयति, वेदवाक्यार्थः कीदृशः इति निर्णयार्थं प्रवृत्तमिदं शास्त्रं मीमांसाशास्त्रं वाक्यशास्त्रम् इत्युच्यते। तस्मादस्माकं पूर्वकाले कश्चन सम्प्रदायः आसीत्। कश्चन पण्डितः अस्ति चेत् अयं महान् पण्डितः पदवाक्यप्रमाणज्ञः। पदवाक्यप्रमाणज्ञः शब्दस्य अर्थः पदशास्त्रं व्याकरणं, वाक्यशास्त्रं मीमांसां, प्रमाणशास्त्रं न्यायं च जानाति। पदवाक्यप्रमाणज्ञः। वाक्यशास्त्रे एव उक्तम् एतद्विषये महावाक्यमित्यस्ति। स्वार्थबोधे समाप्तानां, स्वार्थबोधे समाप्तानाम् इत्यस्ति वा? स्वार्थबोधसमाप्तानाम् अंगांगित्वव्यपेक्षया वाक्यानाम् एकवाक्यत्वं पुनः संहत्य जायते। स्वार्थबोधसमाप्तानां, स्वार्थबोधे कृते सति सर्वेषां शब्दानां स्वीयः अर्थः अस्ति खलु, अथवा सर्वेषां वाक्यानामपि स्वीयः अर्थः सम्भवति, शब्दानामपि सम्भवति। वाक्यार्थं स्वीकुर्मः। बहूनि वाक्यानि सन्ति। यथा कश्चन समूहः, इदानीं सूर्यः अस्तं गच्छन् अस्ति, तस्मात् कारणात् पक्षिणः सर्वे स्वस्वस्थानं प्रति गच्छन्तः सन्ति। वयमपि सम्प्रति गृहं गच्छामः। प्रकरणं भवति खलु एकं, बहूनि वाक्यानि भवन्ति, परस्परं सम्बद्धानि भवन्ति। तानि वाक्यानि यदा स्वस्व अर्थं प्रतिपाद्य विरतानि भवन्ति, तदा किं भवति? अंगांगित्वव्यपेक्षया, अंगांगिभाव अपेक्षया अंगांगिभावः भवति। पूर्वतनं वाक्यम् उत्तरतनवाक्यस्य अङ्गं भवति सम्बद्धत्वात्। तद्वाक्यं तद्वाक्यस्य अङ्गं, तद्वाक्यं तद्वाक्यस्य अङ्गं। एवम् अंगांगिभावः तत्र निष्पद्यते। अंगांगिभावदृष्ट्या पुनः वाक्यानाम् एकवाक्यत्वं। तानि वाक्यानि यानि सन्ति तेषां पुनः एकत्वं स्वीक्रियते। अंगांगिभावकल्पना भवति चेत् एक एव पदार्थः खलु। सत्यम्, अंगांगिभाव स्वीकृते सति एक एव पदार्थः। इदानीम् अत्र उत्पीठिका अस्ति। अत्र उत्पीठिकातः पूर्वम्, उत्पीठिका निर्माणात् पूर्वं 4 पादाः, पुनः 4 फलकानि, पुनः आणिः इत्युच्यते खलु। आणिः अत्र एवं किमुच्यते तत्र भवद्भिः हिन्दी मध्ये कील् कील् इत्युच्यते। एवमत्र कृत्वा कील् कील् भवति। कील् संस्कृते आणिः इत्युच्यते, अणिः इत्युच्यते। अणिः आणिः द्वयमपि। अणिमाण्डव्यः इति प्रसिद्धः महाभारते। अणिमाण्डव्यः महर्षि, प्रसिद्धमहर्षि। अणिमाण्डव्यस्य कथा बहु इण्ट्रेस्टिङ्ग् अस्ति। तथा भवति, पदार्थः भिन्नः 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 भवति। पुनः तेषां योजनं यदा भवति तदा अखण्डपदार्थतया व्यपदेशः भवति। एकम्, इदानीम् अत्र एका उत्पीठिका अस्ति इति उच्यते। एकत्वम् उत्पद्यते खलु। पूर्वं 4 पादाः, 4 फलकानि, पुनः आणयः अपि 4 इति स्वीकुर्मः। एवं सन्ति चेदपि एका उत्पीठिका अस्ति अंगांगित्वव्यपेक्षया।
अंगांगी भाव निष्पद्यते तदृष्ट्या तो एकवाक्यत्वम्। स्वार्थबोधे स्वार्थबोधं कृत्वा समाप्तानां वाक्यानां अंगांगित्व व्यपेक्षया अंगांगी भाव दृष्ट्या पुनः संहत्य नाम समूहीकृत्य राशीकृत्य, संहति नाम राशि समूह, संहन्ति नाम समूहं करोति, संहन्ति नाम समूहं कुर्वन्ति इति अर्थः स्यात् न भवति। संहन्ति संहता संघ्नन्ति, हन्ति अतः घ्नन्ति खलु। भवान् कुत्र अधीतवान्? मम्मटाचार्य गुरुकुले। शङ्कितं भवेत्। मम्मटः सम्प्रति वृद्धो जातः, विश्वविद्यालयं नागच्छति। अग्रे पाठयति कथं भवति? अन्ये पाठयन्ति अग्रे। संहन्ति नाम समूहं कुर्वन्ति इति न करोति इत्येव। पुनः संहत्य पुनः समूहीकृत्य तथा बहूनां वाक्यानामपि एकवाक्यत्वं जायते इति मीमांसाशास्त्रे उक्तं। तत् कुमारलभट्टस्य वाक्यमिति अहं स्मरामि। कुमारलभट्टस्य एव ग्रन्थः, तन्त्रवार्तिकं कुमारलभट्टस्य एव भवति। कुमारलभट्टः खलु मीमांसाशास्त्रे प्रधानः। कुमारलभट्ट एव। जैमिनिः महर्षिर्भवति, तस्य सूत्रस्य प्रधानं भाष्यं कृतवान् शबरः। तौ महान्तौ इति प्रसिद्धौ एव। ततः परं पण्डितमण्डल्यां प्रधानः कुमारलभट्टः। तथैव ये कुमारलभट्टसम्प्रदायम् अनुसरन्ति ते भाट्टाः इति उच्यन्ते, शाबराः इति न, भाट्टाः। तन्त्रवार्तिकस्य इदं वाक्यं, तदपि वाक्यशास्त्रं। तत् बहूनां वाक्यानामपि उच्चयस्य एकवाक्यत्वम् अङ्गीकृतं। पश्यतु, अंगांगित्व व्यपेक्षया अंगांगिभावः तत्र उत्पद्यते इत्येवं दृष्ट्या एकवाक्यत्वं स्वीक्रियते। तत् महावाक्यमिति अस्माभिः उच्यते। कान्सेप्ट् समानं खलु, नामकरणं भिन्नं तद्भवति, तत्र न अस्माकम् आक्षेपः। नाम यत्किञ्चित् भवति। कविः उक्तवान् खलु, कस्मैचिदस्मै नमः। सः यः कोऽपि भवति, सः पदार्थस्तु सिद्ध्यति इत्यर्थः। तत्र वाक्यं यथा शून्यं वासगृहम् इत्यादि। सत्यं वाक्यं सामान्यतः देवदत्तो ग्रामं गच्छति, वाक्यं। महावाक्यं यथा रामायण महाभारत रघुवंशादि। महावाक्यं प्रबन्धः, प्रबन्धे भिन्नानि वाक्यानि भवन्ति खलु, प्रतिश्लोकं भिन्नं भिन्नं वाक्यम्। एकैकं वाक्यं पृथक् अस्ति चेदपि अन्यवाक्येन सम्बद्धमेव तद्भवति। असम्बद्धं वाक्यं ग्रन्थे न भवति। भवति वा? असम्बद्धं वाक्यं ग्रन्थे भवति। रामस्य कथा चलति, सूर्यवंशे रामः उत्पन्नः, एवं जातं युधिष्ठिरः। किमर्थं कथयति युधिष्ठिरः?
असम्बद्धः असम्बद्धस्य ग्रहणं बुद्धिमद्भिः धीमद्भिः न क्रियते अधीराः किमपि कुर्युः अधीराणां यः व्यवहारः अस्ति तमाश्रित्य शास्त्रप्रक्रिया न प्रवर्तते बुद्धिमतां व्यवहारमाश्रित्य शास्त्रप्रक्रिया प्रवर्तते अधीराणां प्रस्तावं भवान् अत्र मा करोतु किमपि कथयतु स्तम्भेन साकं सम्भाषते महावाक्यं रामायण रघुवंश महाभारत रघुवंशादि रघुवंशग्रहणं रघुवंश रामायण महाभारताभ्यां परं रघुवंशमेव महत्काव्यं नैव संशयः संस्कृतवाङ्मये तादृशं नास्ति तत्रापि रामायणं महाभारतं च आर्षं काव्यमित्युच्यते ऋषिनिर्मितं काव्यं कालिदासः न ऋषि कालिदासः पंडितोत्तम श्रेष्ठा प्राज्ञा तेन निर्मितं काव्यं तद्दृष्ट्या कालिदासः बहु श्रेष्ठकविः स्म रामायण महाभारत रघुवंशादि महावाक्यं भवति प्रबन्धः एव महावाक्यम् अन्यत् किमपि नास्ति समग्रग्रन्थस्य एव महावाक्यम् इति नाम इदानीं किं जातं वाक्यलक्षणं प्रतिपादितम् आकांक्षा आसक्त्याद्यंशत्रयोपेतः पदोच्चयः वाक्यं तादृशवाक्यानां समूहः पुनः महावाक्यमित्यपि भवति एवं वाक्यप्रपञ्चः दर्शितः इदानीं पदोच्चयः वाक्यम् इति जातम् इदानीं जिज्ञासवः अत्र पृष्टवन्तः तर्हि किं नाम पदं पदसमूहः वाक्यमित्युक्तं किं नाम पदं तदर्थम् उत्तरो ग्रन्थः अत्र आरभ्यते पदोच्चयः वाक्यमित्युक्तं तत्र किं पदलक्षणम् इत्यतः आह प्रश्नः सम्भवति खलु तथा किं नाम पदं तर्हि पदलक्षण लक्षणं वदति वर्णाः पदं प्रयोगार्हानन्वितैकार्थबोधकाः प्रयोगार्हानन्वितैकार्थबोधकाः वर्णाः पदम् इति अन्वयः अस्ति प्रयोगार्हानन्वितैकार्थबोधकाः वर्णाः पदम् उदाहरणं यथा घटः इति उक्तवान् तत्र वर्णाः पदम् इत्यस्ति वर्णाः पदं वर्णाः कीदृशाः वदति प्रयोगार्हाः भवेयुः अनन्विताः भवेयुः पुनः एकत्वविशिष्टाः भवेयुः अर्थबोधकाः भवेयुः तादृशाः वर्णाः एव पदम् इति सामान्यतः अर्थः स्थूलार्थः इत्थं भवति स्थूलार्थः यथा घटः किमर्थं घटः इति स्वीकृतवान् अत्र अलङ्कारशास्त्रगोष्ठ्यां दर्पणकारस्य भाषणं श्रोतुं केचन नैयायिकाप्यागताः ते दर्पणकारस्य आत्मीया एव सम्भाषणकाले आत्मीयता अस्ति शास्त्रदृष्ट्या वैरुध्यमस्ति चेदपि व्यवहारदृष्ट्या आत्मीयव्यवहारः अस्ति ते कदाचिदपि अलङ्कारशास्त्रगोष्ठीं नागच्छन्ति किन्तु टैम् आसीत् आगतवन्तः गच्छामः गच्छामः इति उक्त्वा प्रोग्राम् चलति गच्छामः इति उक्तवन्तः आगताः स्थिताः तेषामपि सन्तोषः किञ्चित् भवति इति घटः इति स्वीकृतः नैयायिकाः चिन्तयन्ति ओ अस्माकं शास्त्रमपि किञ्चित् जानाति
जानाति इति चिन्तयति। अतः घटः इति किमर्थम्? उच्चारेऽपि क्लेशः अस्ति। प्रातः अस्माभिः मुडि भुक्तं चेत् इदानीम् उच्चारयितुं न शक्यते। घटः इति तावत् प्राणसामर्थ्यं न भवति। महाप्राणवर्णः खलु। प्रयोगार्ह इति विशेषणमस्ति वर्णस्य, तेन प्रातिपदिकस्य व्यवच्छेदः। किमर्थं प्रयोगार्हाः वर्णाः पदं भवति इति उक्तम्। तर्हि प्रयोगार्ह इति किमर्थम् उक्तं? प्रातिपदिकस्य व्यावृत्त्यर्थं, प्रातिपदिकस्य व्यवच्छेदार्थं। व्यवच्छेदः नाम निवारणम्। अन्यथा किं भवति? प्रातिपदिकमपि पदं स्यात्। प्रातिपदिकस्य पदसंज्ञा व्याकरणशास्त्रेऽपि नास्ति। अस्ति वा? प्रातिपदिकस्य पदसंज्ञा नास्ति। सुप्तिगन्तं पदम् इत्युक्ते प्रातिपदिकं यदस्ति तत् सुप्रत्ययान्तं वा तिङ्प्रत्ययान्तं वा भवेदेव, अन्यथा पदत्वं न सिद्ध्यति। वर्णाः पदम् इत्युच्यते चेत् प्रातिपदिके अपि वर्णाः भवन्ति खलु, तत्रापि पदलक्षणं प्रवर्ते, अतिव्याप्तिः स्यात्। तस्मात् प्रयोगार्ह इत्युक्तं। प्रातिपदिकं प्रयोगार्हं न भवति। वैयाकरणानां वाक्यमेव अस्ति खलु, न केवला प्रकृतिः प्रयोक्तव्या, न केवलः प्रत्ययः प्रयोक्तव्यः। महाभाष्यते किञ्चित् वाक्यमस्ति, केवला प्रकृतिः अपि न प्रयोक्तव्या वाक्ये, प्रत्ययः अपि न प्रयोक्तव्यः। रामः अस्य कार्यस्य तृच्छ, तृच्छ नाम कर्ता इति अर्थः। न, रामः अस्य कार्यस्य कृञ्, भवानपि असाधुदर्शी भवति। अस्य कार्यस्य रामः कृञ्, एवं नास्ति। न केवला प्रकृतिः अपि न प्रयोक्तव्या, केवला प्रत्ययः अपि न प्रयोक्तव्यः। प्रकृतिप्रत्यययोगेनैव पदस्य प्रयोगयोग्यता सिद्ध्यति। प्रातिपदिके प्रत्यये च वर्णास्तिष्ठन्ति। वर्णाः पदमित्युच्यते चेत् प्रातिपदिकस्यापि पदत्वं स्यात्। तद्व्यवच्छेदाय, तत्परिहाराय प्रयोगार्हत्वं वर्णानां स्यादेव इति उक्तम्। परन्तु